श्री जानकी स्तुति। श्री गणेशाय नमः। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं। दारिघ्नरणसंहर्त्री भक्तानाभीष्टदायिनीं। विदेहराजतनयां राघवानन्दकारिणीं। भूमिर्दुहितरं विद्यां नमामि प्रकृतिं शिवां। पौलस्त्यैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं। पतिव्रताधूरिणां त्वां नमामि जनकात्मजा। अनुग्रहपरामृद्धिं मनघां हरिवल्लभाम्। आत्मविद्यां त्रयीरूपाम् उमारूपां नमाम्यहं। प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनया शुभां। नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं। नमामि धर्मनिलयां करुणां वेदमातरम्। पद्मालया पद्महस्तां विष्णुवक्षस्थलालयां। नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम्। आह्लादरूपिणीं सिद्धे शिवां शिवकरी सतीं। नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां। सीतां सर्वानवद्याङ्गी भजामि सततं हृदा। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं। दारिघ्नरणसंहर्त्री भक्तानाभीष्टदायिनीं। विदेहराजतनयां राघवानन्दकारिणीं। भूमिर्दुहितरं विद्यां नमामि प्रकृतिं शिवां। पौलस्त्यैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं। पतिव्रताधूरिणां त्वां नमामि जनकात्मजा। अनुग्रहपरामृद्धिं मनघां हरिवल्लभाम्। आत्मविद्यां त्रयीरूपाम् उमारूपां नमाम्यहं। प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनया शुभां। नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं। नमामि धर्मनिलयां करुणां वेदमातरम्। पद्मालया पद्महस्तां विष्णुवक्षस्थलालयां। नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम्। आह्लादरूपिणीं सिद्धे शिवां शिवकरी सतीं। नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां। सीतां सर्वानवद्याङ्गी भजामि सततं हृदा। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं। दारिघ्नरणसंहर्त्री भक्तानाभीष्टदायिनीं। विदेहराजतनयां राघवानन्दकारिणीं। भूमिर्दुहितरं विद्यां नमामि प्रकृतिं शिवां। पौलस्त्यैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं। पतिव्रताधूरिणां त्वां नमामि जनकात्मजा। अनुग्रहपरामृद्धिं मनघां हरिवल्लभाम्। आत्मविद्यां त्रयीरूपाम् उमारूपां नमाम्यहं। प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनया शुभां। नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं। नमामि धर्मनिलयां करुणां वेदमातरम्। पद्मालया पद्महस्तां
विष्णुवक्षस्थलालयां नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धे शिवां शिवकरी सतीं नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां सीतां सर्वानवद्याङ्गी भजामि सततं हृदा जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं दारिघ्नरणसंहर्त्री भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं भूमिर्दुहितरं विद्यां नमामि प्रकृतिं शिवां पौलस्त्यैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं पतिव्रताधूरिणां त्वां नमामि जनकात्मजा अनुग्रहपरामृद्धिं मनघां हरिवल्लभाम् आत्मविद्यां त्रयीरूपाम् उमारूपां नमाम्यहं प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनया शुभां नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरं पद्मालया पद्महस्तां विष्णुवक्षस्थलालयां नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धे शिवां शिवकरी सतीं नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां सीतां सर्वानवद्याङ्गी भजामि सततं हृदा जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं दारिघ्नरणसंहर्त्री भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं भूमिर्दुहितरं विद्यां नमामि प्रकृतिं शिवां पौलस्त्यैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं पतिव्रताधूरिणां त्वां नमामि जनकात्मजा अनुग्रहपरामृद्धिं मनघां हरिवल्लभाम् आत्मविद्यां त्रयीरूपाम् उमारूपां नमाम्यहं प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनया शुभां नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरं पद्मालया पद्महस्तां विष्णुवक्षस्थलालयां नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धे शिवां शिवकरी सतीं नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां सीतां सर्वानवद्याङ्गी भजामि सततं हृदा जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं दारिघ्नरणसंहर्त्री भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं भूमिर्दुहितरं विद्यां नमामि प्रकृतिं शिवां पौलस्त्यैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं पतिव्रताधूरिणां त्वां नमामि जनकात्मजा अनुग्रहपरामृद्धिं मनघां हरिवल्लभाम् आत्मविद्यां त्रयीरूपाम् उमारूपां नमाम्यहं प्रसादाभिमुखीं लक्ष्मीं
क्षीराब्धितनया शुभां नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरं पद्मालया पद्महस्तां विष्णुवक्षस्थलालयां नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धे शिवां शिवकरी सतीं नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां सीतां सर्वानवद्याङ्गी भजामि सततं हृदा जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं दारिघ्नरणसंहर्त्री भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं भूमिर्दुहितरं विद्यां नमामि प्रकृतिं शिवां पौलस्त्यैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं पतिव्रताधूरिणां त्वां नमामि जनकात्मजा अनुग्रहपरामृद्धिं मनघां हरिवल्लभाम् आत्मविद्यां त्रयीरूपाम् उमारूपां नमाम्यहं प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनया शुभां नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरं पद्मालया पद्महस्तां विष्णुवक्षस्थलालयां नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धे शिवां शिवकरी सतीं नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां सीतां सर्वानवद्याङ्गी भजामि सततं हृदा जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं दारिघ्नरणसंहर्त्री भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं भूमिर्दुहितरं विद्यां नमामि प्रकृतिं शिवां पौलस्त्यैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं पतिव्रताधूरिणां त्वां नमामि जनकात्मजा अनुग्रहपरामृद्धिं मनघां हरिवल्लभाम् आत्मविद्यां त्रयीरूपाम् उमारूपां नमाम्यहं प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनया शुभां नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरं पद्मालया पद्महस्तां विष्णुवक्षस्थलालयां नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धे शिवां शिवकरी सतीं नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां सीतां सर्वानवद्याङ्गी भजामि सततं हृदा जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं दारिघ्नरणसंहर्त्री भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं भूमिर्दुहितरं विद्यां नमामि प्रकृतिं शिवां पौलस्त्यैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं
पतिव्रता धूरिणां त्वां नमामि जनकात्मजा अनुग्रहपरामृद्धिं मनघां हरिवल्लभाम् आत्मविद्यां त्रयीरूपाम् उमारूपां नमाम्यहम् प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनया शुभां नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरं पद्मालया पद्महस्तां विष्णुवक्षस्थलालयां नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धे शिवां शिवकरी सतीं नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां सीतां सर्वानवद्याङ्गी भजामि सततं हृदा जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं दारिघ्नरणसंहर्त्री भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं भूमिर्दुहितरं विद्यां नमामि प्रकृतिं शिवां पौलस्त्यैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं पतिव्रता धूरिणां त्वां नमामि जनकात्मजा अनुग्रहपरामृद्धिं मनघां हरिवल्लभाम् आत्मविद्यां त्रयीरूपाम् उमारूपां नमाम्यहम् प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनया शुभां नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरं पद्मालया पद्महस्तां विष्णुवक्षस्थलालयां नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धे शिवां शिवकरी सतीं नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां सीतां सर्वानवद्याङ्गी भजामि सततं हृदा जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं दारिघ्नरणसंहर्त्री भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं भूमिर्दुहितरं विद्यां नमामि प्रकृतिं शिवां पौलस्त्यैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं पतिव्रता धूरिणां त्वां नमामि जनकात्मजा अनुग्रहपरामृद्धिं मनघां हरिवल्लभाम् आत्मविद्यां त्रयीरूपाम् उमारूपां नमाम्यहम् प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनया शुभां नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरं पद्मालया पद्महस्तां विष्णुवक्षस्थलालयां नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धे शिवां शिवकरी सतीं नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां सीतां सर्वानवद्याङ्गी भजामि सततं हृदा।